अथ विष्णुसूक्तम्। ॐ विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विममे रजागं धियोऽस्कभायदुत्तरगम् ततस्थं विचक्रमाणस्त्रेधोरुगायो विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोष्णप्त्रे स्थो विष्णोस्योरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमभिपाथो अस्याम् नरो यत्र देवयवो मदन्ति पुरुक्रमस्य स हि बन्धुरित्था विष्णोः पदे परमे मध्वोत्सः प्रतद्विष्णुस्तवदे वीर्याय भृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषु त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वा हरो मात्रया तनुवा वृधाना न ते महित्वमन्वश्नुवन्ति उभे ते विद्मरजसि पृथिव्या विष्णो देवत्वम् परमस्य वित्से विचक्रमे पृथिवीमेषयेताम् क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासो अस्य कीरयो जनासः पूरुक्षितिगं सुजनिमाचकार देव पृथिवीमेषयेताम् विचक्रमे चतर्चसं महित्वा प्रविष्णुरस्तु तव धस्तवीयान् देशगह्यस्य स्थविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदगं सदा पश्यन्ति सूरयः दिवेव चक्षुरासतम् तद्विप्रासो विपन्यवो जागृवागं तत्समिन्धते विष्णोर्यत्परमं पदम् पर्याप्त्यानन्तरायाय सर्वस्तोमोदिरात्रोत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति। ॐ शान्तिः शान्तिः शान्तिः।